भवावासस्य सङ्गते शुद्धा क्षीरोदकेन स्नापयामि। हे परमेश्वराय नमः, दिव्यमङ्गलविग्रहस्वरूपाय नमः इति शुद्धक्षीरेण स्नापयामि। बोलो शंकर भगवान की जय। हर नमः पानकारसन्निष्ठरस्वादनः शरविनामकाकृतप्रायागो सितारसदाः इति दधि स्नापयामि। दधिग्रावन्नकारसन्निष्ठरस्वादनः शर्वनामकाकृतप्राणायागो सितारसदाः श्री स्वामिने नमः इति दधि स्नानं समर्पयामि। बोलो शंकर भगवान की जय। ततः श्री पार्वती परमेश्वराय नमः इति दधि स्नानं समर्पयामि। ततः श्री स्वामिने नमो नमः। त्वच्चित्रेण पवित्रेण वसा सूर्यस्य रश्मिभिः इति आद्येन स्नापयामि। श्री स्वामिने नमः। शुक्रमसे ज्योतिषे तेजोऽसि देवो वा त्वच्चित्रेण पवित्रेण वसा सूर्यस्य रश्मिभिः श्री पार्वती परमेश्वराय नमः इति आद्येन नमो नमः। ॐ शुक्रमसे ज्योतिषे तेजोऽसि देवो वा त्वच्चित्रेण पवित्रेण वसा सूर्यस्य रश्मिभिः श्री स्वामिने नमः इति आद्ये मादेन सन्दासने मदरक्तामधूसते मधुमाम्ना वनस्पतिर्मधुमागुम् अस्तु सूर्यः माधेर्घामपवन्तनः इति मधुस्नापयामि। ॐ मधुमातार्दाय मधुक्षरन्ति सिन्धुवाः माधेर्न सन्दासने मधुरक्तामधूसते नाम्ने राजर्मित्राय वरुणाय वायुवे बृहस्पतिर्मधुमा फलं मनोहरतफलं पुत्रपौत्रप्रवर्धनं यस्मादस्मात् शिवं मे स्याम् अतः शान्तिं प्रयच्छ मे। परसोदकेन।